शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ तपोभिक्षीणपापानां शान्तानां वीतरागिणां मुमुक्षूणामपेक्ष्योऽयम् आत्मबोधोऽभिधीयते। पूर्व श्लोकत् प्रेम स्मरामः। नवविंशतितम श्लोकतः निषिध्य निखिलोपाधीन् निषिध्य निखिलोपाधीन् नेति नेतीति वाक्यतः नेति नेतीति वाक्यतः विन्द्यादैक्यं महावाक्यैः विन्द्यादैक्यं महावाक्यैः जीवात्मपरमात्मनोः आविद्यकं शरीरादि आविद्यकं शरीरादि दृश्यं बुद्बुदवत्क्षरम् दृश्यं बुद्बुदवत्क्षरम् एतद्विलक्षणं विन्द्यात् एतद्विलक्षणं विन्द्यात् अहं ब्रह्मेति निर्मलम् अहं ब्रह्मेति निर्मलम् देहान्यत्वान्न मे जन्म देहान्यत्वान्न मे जन्म जराकार्ष्यलयादयः जराकार्ष्यलयादयः शब्दादिविषयैः संगो शब्दादिविषयैः संगो निरिन्द्रियतया न च निरिन्द्रियतया न च अमनस्त्वान्न मे दुःख अमनस्त्वान्न मे दुःख रागद्वेषभयादयः रागद्वेषभयादयः अप्राणो ह्यमनः शुभ्र
अपाणो हिमनाशुर इत्यादि श्रुति शासनात् इत्यादि श्रुतिसाधनात् एवं आचार्यः सर्वानपि साधकान् निर्दिशति। जगति अधिष्ठान चैतन्यं तस्मिन्नेव संपूर्णस्य जगतः आरोपणमस्ति। संपूर्णमपि जगत् अनात्मा एव। देहः स्थूलतया यद्दृश्यते तथैव सूक्ष्मदेहः यदनुभूयते न दृश्यते परमनुभूयते। मनरूपेण बुद्धिरूपेण अंतःकरणरूपेण इंद्रियादिरूपेण। अतः एतद् यदपि मनसा बुद्ध्या एवं प्रकारेण विषयी भवति तत्सर्वम् अनात्मक्षेत्रे एव अस्ति। एवं एतत् सर्वमपि उपाध्यन्तर्गतं भवति। उपाधिः इति उच्यते। यथा उपाधिः इति वदामः तर्हि उपहितम् इति चैतन्यं भवति। चैतन्यम् आत्मतत्त्वं तस्मिन् एव एतत् सर्वमपि उपाधि सर्वं सर्वविधं तत्रैव अन्तर्निहितमस्ति। अतः यदा यदा वयं विचारं कुर्मः तदा तदा स्पष्टतया यः अपि अंशः उपाधेः भागः अस्माकं अनुभवस्य विषयः भवति। नाम मनसा बुद्ध्यादिभिः अनुभूयते तत्सर्वम् आत्मा न इति रूपेण विचारः करणीयः। तदर्थमेव न इति नेति इति उच्यते। किमयमात्मा किं देहः आत्मा इति किमयं देहः आत्मा इति नेति न इति। किमिदम् इन्द्रियम् आत्मा इति श्रोत्रेन्द्रियं वा चक्षुरिन्द्रियं वा यत्किमपि इन्द्रियम् अधिकृत्य किमिन्द्रियाणि आत्मा इति नेति। किं मनः आत्मा इति नेति। किं बुद्धिः आत्मा इति नेति। एवं नेति नेति इति प्रक्रियया सदा सर्वदा विवेक बुद्ध्या अनात्मनि यत्र यत्र अहंकारः अस्ति तादात्म्यम् अस्ति तस्य निरासः करणीयः इति एषा प्रक्रिया सूच्यते। एवं प्रतिदिनस्य कार्यम् अहर्निशम् एतादृशं चिन्तनं यदा भवति तदा आत्मनः अनात्मतः पृथक्त्वम् अनुभूयते। अहम न तत् अर्थात अतत् बुद्धिः न भवति। अतस्मिन् तद्बुद्धिः इति अतत् बुद्धिः। अतस्मिन् इत्युक्ते अनात्मनि। अनात्मनि आत्मबुद्धिः इति अतत् बुद्धिः उच्यते। अतत् बुद्धिः न भवति। अतः विचारः करणीयः भवति। विचारार्थमेव उक्तं शरीरादिकं सर्वमपि यत्र अस्माकं तादात्म्यं तादात्म्यात् अहंकारः अहम् इति प्रयोगः भवति तत्सर्वम् आविद्यकमस्ति मायिकमस्ति। माया द्वारा मायायाः कार्यमस्ति अविद्यायाः कार्यमस्ति। एतत् स्थूलदेहः एषः कथमिति
यथा नदीतटेषु अथवा समुद्रतटे वयं किञ्चित् कालं स्थित्वा पश्यामः, जले बुद्बुदाः उत्पद्यन्ते, बुद्बुदवत् जलबिन्दुवत् जलकणवत् उत्पद्यते, पुनः नश्यते, नष्टमपि भवति। एवं देहः अपि उत्पद्यते, यावत् कालपर्यन्तं कर्माणि भोक्तव्यानि सन्ति देहः तिष्ठति, अनन्तरं देहः अपि बुद्बुदवत् नश्यते। एवं एतस्मिन् देहे देहमधिकृत्य एव अहं बालः, अहं वृद्धः, अहं स्त्री, अहं पुरुषः, अहं जन्म प्राप्तवान्, अहं मरिष्यामि इत्यादि रूपेण भयस्य कारणानि सन्ति। एतत् सर्वमपि भयमेव अस्ति। परन्तु यदि अहं देहः न इति बोधः भवति, तदा अहं मरिष्यामि, अहं बालः, वृद्धः इत्यादि अहंकाराः सर्वे अनर्थकत्वं प्राप्नुवन्ति, अनर्थकं भवन्ति इत्यर्थः। एवं स्थूलदेहं प्रति विचारः, तथैव सूक्ष्मदेहं प्रति अपि विचारः। अमरस्त्वान्न मे दुःखरागद्वेष भयादयः, रागादिकम् अपि किमपि मयि न वर्तते। एते सर्वेपि मनसः अथवा बुद्ध्यादीनां धर्माः सन्ति। एवं सूक्ष्म शरीरमपि अहं न, तदपि न इति नेति इति प्रक्रिया यदा विचारः क्रियते, तदा आत्मनि एव स्थितिः भवति। तदा अहम् आत्मा गुडाकेशः, तदानीम् अहमेव तत्र स्थितिः अस्माकं भवति। एवं निरन्तरं प्रक्रियया चिन्त्यमानेन विचारेण आत्मनि स्थितिः भवति। परन्तु केचन कषायाः सन्ति। कषायाः इत्युक्ते कषाय नामना कश्चन संस्कारजन्य दोषः। यावदपि विचारं कुर्मः, अनुक्षणम् अहं कः इति नामस्मरणम् आगच्छति, अहम् अमुकः इति। देहं प्रति अस्माकं तादात्म्यं यदस्ति, बहु पुरातनं तादात्म्यं, तस्माद् अहङ्कारः आगच्छति। देहधर्मान् स्वीकृत्यपि आगच्छति। यावदपि अध्ययनं कुर्वन्ति, उपनिषदः अध्ययनं कुर्वन्ति, परन्तु गृहे कश्चन प्रियः यदा दिवङ्गतः भवति, तदानीं तत्र उपनिषद् ज्ञानं सर्वं बाष्पीभवनं भवति। तस्मिन् समये एकमात्रं रोदनं। कश्चन पृच्छति चेदपि तस्य उत्तरं किं मया कृतं, कस्यापि अहितं न चिन्तितं, जीवने कदापि मया कस्यापि मनसः अपि हानिः न कृता, तथापि किमर्थं भगवान् मया सह एवं करोति। एवं भगवन्तं प्रति अपि तस्य तादृशवाक्यानि भवन्ति, उद्गारः भवति। आहत्य तात्पर्यं किमस्ति, यदि सततं तद्विषये विचारः न भवति, तर्हि अनात्मधर्मः अस्माकम् उपरि आबहोः कालात् प्रभावं जनयति। एतस्मात् कारणात् तस्मात् प्रभावात् वयं विमुक्ताः भवितुं न शक्नुमः। तात्पर्यं किम्? निरन्तरं तस्य चिन्तनं करणीयं भवति। अतः एतदर्थं दिने कार्यसमये तत्समये तु विचारं कुर्मः, परन्तु यावत् शक्यं समयं प्राप्य उपविश्य ध्यानावस्थायां विचारं यदि कुर्मः, तर्हि तेन विचारेण
अंतःकरणस्य वृत्तयः शान्ताः भवन्ति, अस्माकं शान्तस्वरूपस्य प्राप्तिः भवति। शान्तस्वरूपावस्थानं यदा भवति, शान्तस्वरूपे स्थितिः यदा भवति, तदा दिने अपि तद्विषये विचारः योग्यतया प्रचलति। अतः एतदर्थं ध्यानार्थम् अथवा कार्यकरणसमये कथम् अस्माभिः चिन्तनं करणीयं, तदर्थम् आत्मज्ञानं प्राप्य इदानीम् अहं ब्रह्म इति तत् विषये विचारप्रक्रिया, विचारार्थं केचन शब्दाः श्लोकरूपेण अत्र निर्दिश्यन्ते, तेषां किञ्चित् अभ्यासं कुर्मः। निर्गुणो निष्क्रियो नित्यो निर्गुणो निष्क्रियो नित्यो निर्विकल्पो निरञ्जनः निर्विकल्पो निरञ्जनः निर्विकारो निराकारो निर्विकारो निराकारो नित्यमुक्तोऽस्मि निर्मलः नित्यमुक्तोऽस्मि निर्मलः निर्गुणो निष्क्रियो नित्यो निर्विकल्पो निरञ्जनः निर्विकारो निराकारो नित्यमुक्तोऽस्मि निर्मलः। सरलमस्ति। आत्मनः स्वरूपस्य एव अत्र विवेचनमस्ति। प्रतिशब्दम् आत्मनः एव विशेषणानि। निर्गुणः, निष्क्रियः, नित्यः, निर्विकल्पः, निरञ्जनः, निर्विकारः, निराकारः, नित्यमुक्तः अस्मि निर्मलः। क्रियापदम् अन्ते स्थापयति, अन्वयः भवति। अहम् इति पदस्य अध्याहारः करणीयः। अस्मि इति क्रियापदं दृष्ट्वा अहमस्मि इति, अहमस्मि, अहं कः कीदृक् अस्मि, अहं निर्गुणः अस्मि, अहं निष्क्रियः अस्मि, अहं नित्यः अस्मि, निर्विकल्पः, निरञ्जनः, निर्विकारः, निराकारः, नित्यमुक्तः अस्मि इति अन्वयक्रमः। निर्गुणः इत्युक्ते गुणरहितः। यद्यपि निर्गुणस्य व्युत्पत्तिः निर्गताः गुणाः यस्मात् ते निर्गुणाः अथवा सः निर्गुणः इति वक्तुम् इति भवति। परं परमात्मदृष्ट्या यदा विचारं कुर्मः तदा परमात्मनि गुणाः न आसन्, अतः ततः निर्गताः गुणाः इति वक्तुं न भवति। परन्तु जीवात्मदृष्ट्या निर्गुणः इति वक्तुं शक्यते। यतः आदौ अनात्मनि स्थितिः आसीत्, अतः गुणव्यवहारान् सर्वान् स्वीकृत्य स्वस्मिन् आरोप्य अहं तद्वत् व्यवहारं करोमि स्म। अतः अहं गुणयुक्तः आसम्। इदानीं ब्रह्मज्ञानेन, आत्मज्ञानेन, यतः अहम् आत्मा इति यदा बोधः अभवत्, आत्मा तु गुणरहितः अस्ति, अतः मत्तः ते गुणाः निर्गताः इति व्युत्पत्त्या निर्गताः गुणाः यस्मात्, अर्थात् मत्तः सः अहं निर्गुणः। परमात्मदृष्ट्या यदि वयं व्युत्पत्तिं कुर्मः तर्हि नितरां न वर्तन्ते गुणाः यस्मिन्, अर्थात् यस्मिन् गुणाः किञ्चिन्मात्रेण अपि न सन्ति, गुणानां संस्पर्शः अपि नास्ति इति ब्रह्म। तदानीं तथा व्युत्पत्तिः करणीया भवति। निर्गुणः गुणरहितः इत्यर्थः।
निष्क्रियः क्रियारहितः। तथैव मनुष्यः जीवः सदा सर्वदा कर्मणि प्रवृत्तः भवति। कर्मणि प्रवृत्तः भवति अतः क्रियावान्। यस्तु क्रियावान् स विद्वान् इति उच्यते। अर्थात पठित्वा अध्ययनं कृत्वा ज्ञानं प्राप्य यदि सः क्रियाया नास्ति, व्यवहारे नास्ति, प्रवर्तने नास्ति, तर्हि सः विद्वान् इति न उच्यते। अतः यस्तु क्रियावान् स विद्वान् इति वाक्यं भवति। अत्र क्रिया इति मयि अपि कर्माणि आसन्, अहमपि क्रियावान् आसम् सर्वविध कर्मसु। उपासनायां, भक्तौ, कर्मयोगे, यात्रायां, उदरभरणे, गृहपोषणे, उत्तरदायित्व निर्वहणे, सर्वासु क्रियासु अहम् अपि व्यापृतः आसम्। अतः अहं क्रियावान् आसम्। परमात्मज्ञानेन क्रियाः सर्वाः गुणेषु वर्तन्ते, गुणाः गुणेषु वर्तन्ते। मयि क्रियाः न सन्ति, अतः अहं निष्क्रियः। एवमेव नित्यः जन्म कारणात्, देहस्य जन्म इत्यस्मात् कारणात्, देहस्य मरणम् इत्यस्मात् अहं जन्म प्राप्तवान् अस्मि, मम मरणं भविष्यति इति बोधः आसीत्। इदानीम् अहं तु अजः अस्मि। आत्मस्वरूपबोधानन्तरम् अहम् अजः, अजन्मा। अहं पूर्वमपि आसम्, इदानीमपि अस्मि, अनन्तरमपि भविष्यामि। मम कदापि नाशः नास्ति। नित्यः, नित्यः इत्युक्ते सर्वदा, सर्वत्र, सर्वेषु इति नित्यस्य भावः अस्ति। सर्वदा, सर्वदा इत्युक्ते सर्वकालेषु। पूर्वमपि आसम्, इदानीमपि अस्मि, इदानीमस्मि एव, अनन्तरमपि भविष्यामि इति सर्वदा। अर्थात भूत भविष्यत वर्तमान इत्यादि सर्वेषु कालेषु मम स्थितिः वर्तते एव, कदापि अभावः नास्ति इति सर्वदा। सर्वत्र, सर्वत्र इत्युक्ते अत्र अस्मि, अन्यत्रापि अस्मि, सर्वस्थानेषु इत्यर्थः। सर्वत्र तथैव सर्वेषु, सर्वेषु इत्युक्ते अहम् एतस्मिन् शरीरे अस्मि, यस्य शरीरस्य स्वामी इति कथनम् उच्यते। अहं तस्मिन् शरीरे अस्मि, तस्मिन् शरीरेपि अस्मि, यः प्रसादः इति उच्यते, यः विवेकः इति उच्यते, यः जयन्ती इति उच्यते। तेषु देहेषु यः पशुः पक्षी, सर्वत्र अहमस्मि। न केवलम् अहं परमात्म चैतन्यं ब्रह्म न केवलं जीवात्मनि वर्तते, अर्थात जीवेषु मात्रम्, अपितु अन्य सर्वेषु पदार्थेषु अपि अस्ति। परमात्म चैतन्यं यथा देहे अस्ति तथैव एतस्मिन् पुस्तके अपि अस्ति, एतस्मिन् संगणके अपि अस्ति, एतस्मिन् यन्त्रे अपि अस्ति। यन्त्रात् बहिरपि अस्ति, संगणकात् बहिरपि अस्ति, पुस्तकात् बहिरपि अस्ति। पुस्तकं भिन्नमस्ति, यन्त्रं भिन्नमस्ति। अतः यन्त्रं पुस्तकं तद् न नित्यं, यत्र भेदः सम्भवति। पुस्तकम् अत्र अस्ति, अन्यत्र नास्ति, अतः अनित्यं। परमात्मा अत्र अस्ति, अन्यत्रपि अस्ति, अतः नित्यं। पुस्तकम्, एतत् पुस्तकमस्ति, यन्त्रं नास्ति, तद् यन्त्रमस्ति, तत् पुस्तकं नास्ति। अतः पुस्तकं पुस्तकत्वं पुस्तकेव, यन्त्रत्वं यन्त्रे
द्वयोः पृथक् परमात्मा पुस्तकरूपेण अपि परमात्मा यन्त्ररूपेण अपि परमात्मा अतः पुस्तकेपि यन्त्रेपि एवं सर्वकालेषु सर्वदा इति नित्यस्य व्याख्या अस्ति अतः अहम् अपि नित्यः चेतनः एतस्मात् अहं नित्यः अस्मि निर्विकल्पः निर्गताः विकल्पाः यस्मात् सः निर्विकल्पः अर्थात मयि इदानीं मनसः एकेपि विचाराः न सन्ति बुद्धेः वृत्तयः अपि न सन्ति सर्वेपि विकल्पाः संशयाः विचाराः वृत्तयः ते सर्वेपि इदानीं समाहिताः सन्ति अतः परमात्म भावरूपेण परमात्म तत्वरूपेण तत्र वृत्तिरपि नास्ति एकमात्रं ब्रह्म एव अस्ति ब्रह्माकार वृत्तिरपि ब्रह्मज्ञान अवस्थान निमित्तमेव भवति अतः ब्रह्माकार वृत्तिः इति न ब्रह्म तदपि अनात्म क्षेत्रे अस्ति अंततो गत्वा ब्रह्माकार वृत्तिरपि लयं प्राप्नोति ब्रह्म मात्रमेव तिष्ठति अतः तत्रापि ब्रह्म तस्मिन् ब्रह्मणि न वृत्तयः न विकल्पाः न चिन्तनं न विचाराः यावत् कालपर्यन्तं विचारं कुर्मः तावत् कालपर्यन्तम् अहं ध्याता अहं चिन्तकः अहं ध्यानं करोमि मम ध्येयः आत्मतत्त्वम् इति ध्येयः परमात्मतत्त्वं ध्येयः अहं ध्याता ध्येयः ध्यानम् इति त्रिपुटी तत्र वर्तते परमात्मनि अवस्थानं यदा भवति वृत्तयः अपि समाप्ताः भवन्ति लयं प्राप्नुवन्ति तत्र त्रिपुटी न तिष्ठति केवलं परमात्म तत्त्वमेव तत्र तिष्ठति इति भावः एवं निर्विकल्पः यदा विकल्पाः अपि निर्गताः भवन्ति तदा विकल्पाः विषयान् अधिकृत्य भवन्ति विषय चिंतन द्वारा एव विकल्पानाम् आवेशः भवति वृत्तयः भवन्ति यदि विषयाः न सन्ति विकल्पाः न सन्ति तर्हि अहं कथं कीदृशः भवामि मम कुत्र आसक्तिः भवेत् अतः निरञ्जनः निर्गतम् अंजनम् अंजनम् इत्युक्ते आसक्तिः शक्तिः रागः रञ्जनं रञ्ज धातु रागः तस्मात् एव राग शब्दस्य उत्पत्ति भवति रागः अर्थात् निरञ्जनः सर्वविध रागाः मत्तः निर्गताः भवन्ति अहं निरञ्जनः अस्मि निर्विकारः मयि केऽपि विकाराः न सन्ति परमात्म तत्त्वे ज्ञाते सति परमात्मनि केऽपि विकाराः न सन्ति अहम् आत्मा इति आत्मा एव चैतन्यम् इति बोधः चेत् कथं मयि विकाराः भवितुम् अर्हन्ति अतः मयि केऽपि विकाराः न सन्ति विकाराः भवन्ति चेत् तत्र चयम् अपचयम् क्षया क्षयं वृद्धिः इत्यादिकं सर्वं प्राप्यते विकाराः न सन्ति चेत् चयापचयः नास्ति क्षयवृद्धिः नास्ति जन्म मरणं नास्ति केऽपि भावविकाराः एते षड्भावविकाराः एव तत्र शरीरे इत्युक्ते देहे विद्यमानाः भवन्ति अहं देहः नास्मि चेत् मयि विकाराः कथं सम्भवन्ति अतः निर्विकारः निराकारः नास्ति आकारः मम आकारः अपि नास्ति ब्रह्मणः निराकारे ब्रह्मणि एव सर्व आकाराणां प्रतीतिः अस्ति सर्व आकारान् स्वीकृत्य ब्रह्म तत्तत् आकारं प्राप्नोति इति नास्ति तस्मिन् एव प्रतीयते तत्सर्वं ब्रह्मत्व स्वयं निराकारतामेव निराकाररूपेण एव वर्तते अतः निराकारः
अहम चेतनः ब्रह्म परमात्म तत्त्वम् इति बोधा चेत अहम आत्मा निराकारः इति। एवं एते सर्वे केपि अंशाः यदि न सन्ति तर्हि आत्मनि कः दोषः? एकः अपि दोषः नास्ति। आत्मनि आकारत्वं दोषः, आत्मनि विकाराः दोषः, आत्मनि आसक्तिः दोषः, आत्मनि वृत्तयः चिन्तनं विकल्पाः दोषः, आत्मनि अनित्यता दोषः, आत्मनि क्रिया कर्माणि दोषः, आत्मनि गुणाः दोषाः। एते केपि दोषाः आत्मनि न सन्ति चेत् आत्मा निर्मलः सर्वमलरहितः। एवं एते केपि दोषाः न सन्ति निर्मलः आत्मा चेत् आत्मनि बन्धनं कुतः भवितुमर्हति? बन्धनस्य एकमपि कारणं नास्ति, केनापि सह संगः नास्ति, अतः आत्मा कीदृशः अस्ति? नित्यमुक्तः। मम बन्धनमस्ति चेत् अहं मुक्तः भवितुं प्रयासं करोमि, मम बन्धनमेव नास्ति तर्हि कः प्रयासः? इत्युक्ते किम् अध्ययनं, किं पठनं, किं ध्यानं, कः जपः, किं कर्म, किं कार्यं, कुत्र यात्रा, कस्य दर्शनं, किं पूजनं, न किमपि अपेक्षते। यदि बन्धनमस्ति तर्हि बन्धनस्य निर्मोचनाय प्रयत्नः करणीयः भवति। आत्मनि तु बन्धनमेव नास्ति, परन्तु एतत् सर्वम् आत्मबोधे एव चिन्तनीयम्। यावत् कालपर्यन्तम् आत्मस्वरूपावस्थानं न भवति तावत् कालपर्यन्तम् एतानि वाक्यानि स्वीकृत्य तथा व्यवहारः न करणीयः, न चेत् आत्मना सह छलं भवति, दोषः इति। एवम् एतादृशः अहम् इत्युक्ते ध्यानावस्थायाम् आदौ चिन्तनं करोति चेत् अनन्तरमपि तादृक्चिन्तनं प्रचलति। नेत्रे निमील्य वेदान्तिकं ध्यानं कर्तुं यदा मया उक्तं, वेदान्तिकं ध्यानं करोति नेत्रे निमील्य, मनः अस्ति, मनः कुत्रचित् गच्छति, कुत्र गच्छति इति विषयः अवगन्तव्यः। यस्मिन् विषये गच्छति तस्य विषयस्य विचारः करणीयः। यदि मनः किमपि प्राप्तुं व्यवसाय संदर्भं दृष्ट्वा अथवा कमपि संदर्भं प्राप्य तत्र गच्छति तदा तद्विषये चिन्तनं करणीयं। व्यापारः अस्ति इत्युक्ते क्रिया अस्ति, क्रिया अस्ति चेत् अनुक्षणमेव किं चिन्तनं करणीयं? मयि तु कापि क्रिया नास्ति, अहम् अक्रियः, अहं निष्क्रियः। निष्क्रियः इति उक्त्वा आत्मनि क्रियायाः आरोपः दूरीकरणीयः। अहं निष्क्रियः। अतः ध्यानावस्थायां कथं चिन्तनं करणीयं? यदा विचारः आगच्छति नेत्रे निमील्य उपविष्टाः वयं निष्क्रियोऽहम् उच्चैः अस्ति, यतः वदामि, अन्यथा मनसि वक्तव्यं निष्क्रियोऽहम्। यदा यदा देह संबंधी विचाराः आगच्छन्ति, मम देहः वा अन्यस्य देहः वा अथवा वस्तु पदार्थ विषये अपि गुणसान्दर्भिकम् अस्ति, निर्गुणोऽहम्। यदा यदा अनित्यता विषये विचारः आगच्छति, मरणादि विषयम् अथवा अन्य विषयं स्वीकृत्य नित्योऽहम्। यदा बन्धनम् अनुभूयते नित्यमुक्तोऽहम्। एवं प्रकारेण यदा यदा एते भावाः आगच्छन्ति तदा तदा अस्माभिः तादृक् चिन्तनं करणीयं। मनसि एतादृक् चिन्तनं क्रियते चेत् ते भावाः गच्छन्ति। निर्गुणोऽहम्, निष्क्रियोऽहम्, नित्योऽहम्। एवं कृत्वा वयं मनः यदि
कुत्रचित् गच्छति ततः आनयामः। निष्क्रियोऽहम् इति कथनेन सह एव मनः प्रत्यागच्छति, मनः तिष्ठति। एवं सावधानी अस्ति, जागरूकता अस्ति चेत् मनसः धावनं यत् पूर्वं गच्छति स्म, अर्धघण्टा अनन्तरं बोधः भवति स्म, रे रे अहं कुत्र गतवान् आसम्, तस्य कालस्य इदानीं न्यूनता भविष्यति। इत्युक्ते अर्धघण्टायां बोधः भवति स्म, तदस्थाने 10 निमेषेषु 8 निमेषेषु बोधः भवेत्। एवं कृत्वा क्षणाभ्यन्तरे बोधः भवेत्। एवं कृत्वा मनः आगत्य शीघ्रं गच्छति स्म, तदपेक्षया किञ्चित् कालानन्तरं गच्छेत्। इत्युक्ते यदा सावधानी अस्माकं किञ्चित् न्यूना भवेत् तदा मनः गच्छेत्। यथा बालः, माता सावधानतया नास्ति चेत् बालः गच्छति, तद्वत् मनः अपि बालवत्, सावधानी नास्ति मनः गमिष्यति, सावधानी अस्ति चेत् मनः अधिकं कालं तिष्ठति। पूर्वं 5 निमेषाभ्यन्तरे 50 वारं गच्छति स्म, इदानीं 5 निमेषाभ्यन्तरे एकवारं गच्छति। भेदः अभवत् अभ्यासेन। एवं मनसः निग्रहः अपि भवति, अभ्यासः भवति, स्वरूपस्य स्थितिः निरन्तरं वर्धते इति। एवं एतेन प्रकारेण अभ्यासः करणीयः। इतोपि अग्रे अभ्यासं सूचयति अग्रिमश्लोकः। अहमाकाशवत् सर्व अहमाकाशवत्सर्व बहिरन्तर्गतोच्युतः बहिरन्तर्गतः सदा सर्वसमः शुद्धः सदा सर्वसमशुद्धः निस्सङ्गो निर्मलोऽचलः आकाशवत्सर्वं बहिरन्तर्गतोच्युतः सदा सर्वसमशुद्धो निस्सङ्गो निर्मलोऽचलः। अहम आकाशवत् सर्वबहिरन्तर्गतः अच्युतः सदा सर्वसमः शुद्धः निस्सङ्गः निर्मलः अचलः। तथैव स्वरूपविषये एव चिन्तनमस्ति। अत्र तु वयं चिन्तनं कुर्मः अहं निर्गुणः, अहं निर्गुणः, अहं निष्क्रियः इति यदा विचारं कुर्मः तदा अहं तु देहं स्वीकृत्य व्यवहारं करोमि, देहे विद्यमानः अस्मि, देही आत्मा इति तद्रूपेण विचारं करोमि। अतः मम देहपर्यन्तमेव विचारः अस्ति। नाहं देहः इति उक्तं चेतपि अहं देहः न, तावानेव विचारः। ब्रह्म चैतन्यं केवलं देहपर्यन्तमेव अस्ति वा? ब्रह्म चैतन्यं तु एकम् अद्वयम् अद्वितीयं, तद् एकमेव अस्ति, सर्वत्र तदेव अस्ति। अत्र वा अंतरिक्षे वा, एतस्मिन् देशे वा अन्य देशे वा, सर्वत्र ब्रह्म चैतन्यम् एकम् अद्वयम् अखण्डम् एकरसं तदेव अस्ति। इदानीम् अहं देहपर्यन्तं विचारं करोमि चेत् देहात् बहिः अपि परमात्मा अस्ति वा नास्ति? देहात् बहिः परमात्मा अस्ति, तर्हि अत्र देहे परमात्मा, देहात् बहिः परमात्मा इति उभयमपि भिन्नं वा एकमेव इति विचारः। अतः एकमेव। कथं? यथा आकाशः
एकः एव आकाशः परम एकं घटं स्वीकृत्य घटाकाशः इति उच्यते। तथैव आकाशवत् सर्वव्यापकः अयम् आत्मा चैतन्यं ब्रह्म मम देहं स्वीकृत्य अहम् इति यत्र व्यवहारं करोमि, अहं निष्क्रियः इति यत्र वदन्नस्मि, तदहम् इत्युक्ते देहमधिकृत्य अस्ति खलु। अतः यथा घटं स्वीकृत्य घटाकाशः, तथैव अहं स्वीकृत्य अहम् इति उपाधिं स्वीकृत्य व्यवहारः अस्ति। घटरूप उपाधिं स्वीकृत्य घटाकाशवत्, अहम् इति देहरूप उपाधिं स्वीकृत्य अहम् इति। अन्यथा ब्रह्म तस्य कृते अहम् इति वक्तुं का आवश्यकता अस्ति? भवान् अस्ति इत्यस्मात् कारणात्, त्वम् असि इत्यस्मात् कारणात्, सः अस्ति इत्यस्मात् कारणात्, ते सन्ति इत्यस्मात्, तदस्ति इत्यस्मात् भिन्न भिन्न पदार्थानाम् उपस्थितिः अस्माकं पुरतः, भिन्न भिन्न पदार्थ रूप जीवानामपि उपस्थितिः अस्माकं पुरतः। एतस्मात् कारणात् त्वं, सः, एषा, सा, ते, एते, भवान्, भवती, पुरुषः, स्त्री इत्यादि विविध प्रकारेण व्यवहारः। तस्मात् कारणात् मम कृतेपि किमपि एकः शब्दः कश्चन आवश्यकः खलु। अतः तदर्थम् अहम् इति अस्ति। अन्यथा परमात्म चैतन्यस्य कृते एकः अद्वयः एव परमात्मा चेत् अहं किं, त्वं किं, सः, एषः कस्यापि पदस्य आवश्यकता नास्ति। अहम् अपि परमात्मा, तुमपि परमात्मा, सोऽपि परमात्मा इति भिन्न भिन्न उपाधिं विचिन्त्य एव तया दृष्ट्या अहम् इति परमात्मनः संबोधनस्य कृते अहम् अंश रूप निरूपणम् अत्र दृश्यते। तद्वत् विचारः आवश्यकः भवति। अतः आकाशवत् चैतन्यं ब्रह्म अपि सर्वव्यापकम् अस्ति। एकं घटरूप उपाधिं स्वीकृत्य घटे विद्यमानम् आकाशं स्वीकृत्य घटाकाशः इति व्यवहारः। तथैव आत्मचैतन्यं सर्वत्र एकमद्वयमेव अस्ति। देहरूप उपाधिं स्वीकृत्य अहं त्वम् इति व्यवहारः। अतः अहं न केवलं देहे परम आकाशवत् सर्वव्यापकः अस्मि। इत्युक्ते देहस्य अन्तः अपि अस्मि, देहस्य बहिरपि अस्मि। सर्व इत्युक्ते सर्वत्र, सर्वदेहेषु, सर्वस्थानेषु, सर्वकालेषु, सर्वत्र अहं विद्यमानः। एतस्मिन् देहे अन्तः अपि अस्मि, देहात् बहिरपि अस्मि। सर्वबहिरन्तर्गतः अहम् अच्युतः। मम कदापि च्यवनं नास्ति। अहम् अच्युतः एव अस्मि। पतनं नास्ति, कदापि नास्मि इति नास्ति। सदा सर्वसमः, सर्वेषु सर्वत्र सर्वपदार्थेषु एक समानतया अहमस्मि। एक समानतया अस्मि इत्युक्ते यथा पिपीलिका अस्ति, तर्हि पिपीलिकायाः सर्वदेहे परमात्मा अस्ति वा नास्ति? अस्ति। पिपीलिका इति जीवात्मा खलु। पिपीलिका मरणं प्राप्नोति, अपरस्मिन् जन्मनि गजः भवति। इदानीं पिपीलिकायाः देहे विद्यमानः परमात्मा आत्मा पिपीलिका आकारेण अति सूक्ष्माकारः आसीत्। इदानीम् अपरस्मिन् जन्मनि गजः अभवत्। तर्हि गजस्य सम्पूर्ण देहे
पिपीलिका आकारेण विद्यमानः सः परमात्मा ब्रह्मचैतन्यं गजस्य देहस्य कस्मिन् भागे भवेत्? कस्मिन् भागे भवेत् इति प्रश्नः अस्थाने अस्ति। गजस्य सम्पूर्णदेहे अस्ति। एवं एषः परमात्मा सर्वदेहेषु सर्वत्र समानतया अस्ति। भेदः उपाधौ अस्ति। पिपीलिकायाः उपाधि लघ्वी, अतः पिपीलिकायाः शक्तिः लघु लघ्वी। पिपीलिकायाः देह अनुसारमेव पिपीलिकायां सामर्थ्यं, गजस्य देह अनुसारं देहानाम् उपाधि, गजस्य उपाध्यनुसारं देहानुसारं गजस्य सामर्थ्यम्। एवं सदा सर्वसमः अहम्। अहं किमर्थम्? अहमेव चैतन्यं परमात्मा ब्रह्म इति मम बोधः। तस्मात् अहं सर्वसमः, शुद्धः, निस्सङ्गः, कदापि गुणैः सह अनात्मभिः सह मम संगः नास्ति एव। यथा रज्ज्वायां सर्पः दृश्यते, यदा रज्ज्वायां सर्पः दृश्यते, रज्जुः इति न अनुभूयते, सर्पः इति अनुभूयते। रज्जुः इति ज्ञानानन्तरं सर्पः अनुभूयते, तत्र न अनुभूयते। रज्जुः इति ज्ञानानन्तरं सर्पः न दृश्यते। तदा सर्पः तु गतः, परन्तु रज्ज्वायाः उपरि सर्पस्य किञ्चित् चिह्नं तु स्यात्। सर्पस्य जिह्वा वारं वारं बहिरागच्छति स्म, किञ्चित् विषं स्यात्, न भवेत्? किमर्थं? संगः आसीत् खलु। कदापि संगः एव नासीत्, कदापि संगः नासीत्, स्पर्शापि नासीत्। तद्वत् आत्मनः अनात्मभिः सह कदापि संगः एव नास्ति, स्पर्शः एव नास्ति। एतत् सर्वं मायिकम् अस्ति, माया द्वारा प्रतीतिः अस्ति इति वक्तुमेव अत्र उच्यते शुद्धः, निस्सङ्गः, निर्मलः, सर्वमलरहितः, सर्वदोषरहितः, अचलः, अस्थिरः नास्ति। अचलः अस्ति इत्युक्ते स्थिरः अस्ति। स्थिरः अस्ति इत्युक्ते कल्पनां करोतु। एकः एव परमात्मा अस्ति, ब्रह्मचैतन्यं सर्वव्यापकम् अस्ति, सर्वत्र अस्ति। अतः यथा भूकंपः भवति तथैव परमात्मनि अपि कदाचित् कम्पः भवेत्। किञ्चित् वामदक्षिणं कुर्यात् वा न कुर्यात्? परमात्मा चैतन्यम् उपरि यथा किञ्चित् गच्छेत्, यदि वामदक्षिणं करोति तर्हि ब्रह्मचैतन्यस्य वामभागे किञ्चित् हाल् अस्ति, स्थानमस्ति। इत्युक्ते एकं हाल् अस्ति, ब्लाक् अस्ति, स्थानमस्ति, एकः ब्रह्म अस्ति इति। अतः अद्वयं ब्रह्म न भवति। ब्रह्म एवमेव अस्ति, एवमपि कर्तुं न शक्नोति, एवमपि भवितुं न शक्नोति। एवमेव अस्ति, अचलम्। चलनं तु उपाधिषु वर्तते। अतः अहं निर्मलः अचलः इति। सदा सर्वदा यदा अस्माकं मनसि चञ्चलता भवति, विकाराः आगच्छन्ति, अचलोऽहम्। यदापि संस्कारवशात् केचन संस्काराः स्मरणे आगच्छन्ति, सम्बन्धस्य मनुष्यस्य स्त्रीरूपेण पुरुषरूपेण, तदा तस्मिन् समये चिन्तनीयं कथमिति,
निर्मलोऽहम् निस्सङ्गोऽहम्। जीवने कश्चन दोषः जातः, तं दोषम् इदानीं स्मरामः। ध्यानसमये दोषाः स्मरणे आगच्छन्ति, तदानीं ते दोषाः पूर्वं जाताः अनात्मक्षेत्रे गुणाः गुणेषु वर्तन्ते। अहं तु कीदृशः? अच्युतः, अच्युतोऽहम्, निष्कलङ्कोऽहम्। एवं आत्मना शुद्ध स्वरूपस्य स्मरणं भवति। यदा आत्मना शुद्ध स्वरूपस्य स्मरणमस्ति तदा व्यवहारे पूर्वं ये केऽपि दोषाः जाताः स्युः ते दोषाः अपि अत्र न भविष्यन्ति। यतः अहम् आत्मा चैतन्यं ब्रह्म, तस्मात् एव उपाधेः प्रवर्तनं प्रवृत्तिः अस्ति। तस्मादेव मनः संकल्प विकल्पं करोति। यदि अहम् असंगतया निस्संगतया वर्ते तर्हि मनसः सामर्थ्यं कुत्र अस्ति किमपि वर्तनं कर्तुम्? अतः प्रमादेन अपि अस्माकं देहतः दोषाः भवितुं न अर्हन्ति। अतः यदा एतादृशम् अस्माकं सामर्थ्यं प्रवर्धते तदा अस्माकं देहद्वारा ते दोषाः कदापि भवितुं नार्हन्ति। एतदपि स्मरणीयम्। अतः पूर्वं ये केऽपि दोषाः जाताः ते अज्ञानेन अनात्मनि स्थित्वा आसन्। इदानीम् आत्मज्ञानानन्तरं ते दोषाः उपाध्यन्तर्गताः आसन्, न मयि। अहं तु शुद्धः, निष्कलः, निष्कलङ्कः, निर्मलः, अचलः, स्थिरः, सर्वसमः, आकाशवत् सर्वव्याप्तः। देहपर्यन्तमेव चिन्तनं भवति चेत् तदा आकाशवत् सर्वव्यापकः, सर्वव्यापकः, सर्वव्यापकोऽहम्, अचलोऽहम्, निष्क्रियोऽहम्। एवं चिन्तनं, चिन्तनस्य एषः प्रकारः। इतोपि अग्रे सूचयति, एवं प्रतिदिनं करोति चेत् तस्य किं फलम्? एवं निरन्तराभ्यस्ता ब्रह्मैवास्मीति वासना। ब्रह्मैवास्मीति वासना हरत्यविद्या विक्षेपान् हरत्यविद्या विक्षेपान् रोगानिवरसायनम्। रोगानिवरसायनम्। एवं निरन्तरभ्यस्ता ब्रह्मैवास्मीति वासना हरत्यविद्या विक्षेपान् रोगानिवरसायनम्। एवं निरन्तराभ्यस्ता ब्रह्म एव अस्मि इति वासना हरति अविद्या विक्षेपान् रोगान् इव रसायनम्। एवं अर्थात पूर्वोक्त प्रकारेण यथा पूर्वमुक्तं तदनुसारं निरन्तराभ्यस्ता किं तद ब्रह्म एव अस्मि इति वासना। वासना इत्युक्ते संस्कारः। इति एवं संस्कारः, कीदृक् संस्कारः? ब्रह्म एव अस्मि इति, अहं ब्रह्मेव अस्मि इति निरन्तरम् अभ्यासं यदा कुर्मः तदा निरन्तर अभ्यासेन पूर्वं यत्र अहं देहः, अहं सुखी, अहं दुखी इति भिन्न भिन्न रूपेण संस्कारः आसीत्, संस्काराः आसन्,
तेषाम् उपरि इदानीं नूतनः संस्कारः अभवत्। कः नूतनः? देहमधिकृत्य जन्म मृत्युरूप संस्कारः आसीत्, इदानीं नाहं देहः। अतः तस्य संस्कारस्य उपरि अहं देहः नाहं देहः इति संस्कारः। इत्युक्ते अहं देहः न इत्युक्ते किम्? अहं ब्रह्म। नाहं देहः इत्यस्य अर्थः कः? अहं ब्रह्म एव अस्मि, अहं ब्रह्म इति चिन्तनं। देहरूपनिरस्करणं, तस्य निष्कासनं भावस्य। एवं निरन्तरं प्रतिपदं सर्वत्र यत्र यत्र पूर्वसंस्काराः नयन्ति स्म तत्र तत्र तेषां संस्काराणां निराकरणं। निराकरणम् इत्युक्ते अत्र तथा नास्ति। एकस्मिन् कण्डोले 15 फलानि सन्ति, तानि फलानि निष्कास्य क्षिपामः। तादृशनिष्कासनं निराकरणं नास्ति। यतः ते तु संस्काराः सूक्ष्मतया उपाधौ विद्यमानाः सन्ति। उपाधौ मम तादात्म्यम् अस्ति इत्युक्ते मयि तेषां प्रभावः अस्ति। अहं तादात्म्यं तस्मात् बहिः निष्कासयामः, तादात्म्यम् अपसारयामः, तदानीं ते शीघ्रतया अपगच्छन्ति इति नास्ति। मनसि तादात्म्य निस्सरण समये, निष्कासन समये एव, अपसरण समये एव अस्माकं सूक्ष्म संस्काराः तु अंतःकरणे सन्ति। अंतःकरणं तु पूर्णतः निर्गतं नास्ति, इदानीमपि अस्ति। चिन्तनम् चिन्तनार्थम् अंतःकरणस्य एव सहयोगः अस्ति। मनसा चिन्तनं, बुद्ध्या चिन्तनं। यदा नाहं देहः इति चिन्तनं कुर्मः तर्हि तत्र बुद्ध्या, विवेकवती बुद्धि एव अहं देहः न इति चिन्तनं करोति। अंतःकरणमस्ति, अतः अंतःकरणे विद्यमानाः संस्काराः एवं तु समाप्ताः न भवन्ति। तदा किं करणीयं? भित्तौ यदि वर्णः अस्ति, बालाः तत्र अंकनीं स्वीकृत्य, लेखनीं स्वीकृत्य लिखन्ति। किं करणीयं? पुनः वर्णलेपनं करणीयम्। तस्मिन् यत्र कलङ्कः अस्ति तत्र अन्यस्य वर्णस्य स्थापनम्। अत्र पूर्व ये संस्काराः सन्ति तेषाम् उपरि अन्यः संस्कारः आरोपणीयः। पूर्व संस्काराः के आसन्? अनात्म क्षेत्रान्तर्गताः आसन्। इदानीन्तन संस्काराः ब्रह्म संस्कारः। अहं ब्रह्म भावः इति, अहं ब्रह्म भावयामि इति संस्कारः। अतः एषा वासना, अहं ब्रह्म एव अस्मि इति वासना कथमस्ति? निरंतर अभ्यासेन प्राप्ता अस्ति। अतः निरंतराभ्यस्ता वासना जाता। निरंतराभ्यस्ता वासना, निरंतर अभ्यास द्वारा प्राप्तः यः संस्कारः अहं ब्रह्म एव अस्मि इति संस्कारः अविद्या विक्षेपान् हरति। अविद्यायाः सर्वान् विक्षेपान्, दोषान् हरति, दूरं करोति। अविद्या तत्कार्य सहितं सर्वमपि ज्ञानेन अविद्या तो गता। अविद्या इत्युक्ते अज्ञानम्। अहं ब्रह्मास्मि इति ज्ञानं प्राप्य अहं मनुष्यः, स्त्री, पुरुषः इत्यादि अज्ञानं तु गतम्। परं संस्कारः अस्ति, सूक्ष्म संस्कारः अस्ति, मध्ये मध्ये स्मरणे आगच्छति, स्मर्यते। अथवा स्त्री देहः अस्ति, अहं यद्यपि स्त्री नास्मि इति मम ज्ञानम् अस्ति, परन्तु देहः यावत् कालम् अस्ति तावत् कालपर्यन्तं स्त्री रूपेण आचरणं तु अस्ति, व्यवहारः अस्ति। संसारे प्रवृत्तिः नास्ति, परन्तु व्यवहारः अस्ति। अतः तत्सह संस्कारः अपि किञ्चित् अस्ति। यद्यपि अंतरतमं पश्यामः चेत् संस्कारः नास्ति, स्त्रीत्व संस्कारः नास्ति, परं बाह्यदृष्ट्या तु संस्कारः वर्तते। स्त्री संस्कारः, पुंस्त संस्कारः।
भवति। अतः तस्यां स्थितौ किमुच्यते? अविद्या निरासः तु अभवत्, अज्ञान निवृत्तिः अभवत्, नाहं नाहं देहः इति ज्ञानेन, नाहं स्त्री नाहं पुरुषः इति निराकरणं तु भवति। परं देहः वर्तते, देहः अज्ञानस्य कार्यमस्ति, अविद्यायाः कार्यमस्ति। अतः अविद्या अज्ञानं तस्य कार्यम् एवं अभ्यासेन गच्छति, कार्येण सह सपरिवारं गच्छति अविद्या। अतः अविद्या विक्षेपाः, एतदेव एषः एतेव विक्षेपाः सन्ति। एते सर्वेपि विक्षेपाः कथं गच्छन्ति? यथा रसायनं रोगान् दूरीकरोति। रसायनम् इत्युक्ते औषधिः, आयुर्वेदिकम् औषधं भवति, रसरसायनम् इति औषधिः। यथा औषधिः रसायनं किं करोति? रोगान् अपहरति। तथैव रसायनवत् एतत् एषः यः संस्कारः, वासना, अहं ब्रह्मेव अस्मि इति अस्माकं सर्वान् अपि मलविक्षेपान् अविद्यायाः परिवारं समूलं नाशयति इत्यर्थः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवाद स्वामी। धन्यवादः। ॐ। धन्यवाद स्वामी, प्रणमामि। धन्यवादः। धन्यवादः। शिष्याः बहु उत्तमाः सन्ति, इदानीं प्रश्नाः न भवन्ति। ब्रह्मैव ब्रह्मैव अहं ब्रह्मैव अस्मि इति अपि वासना एव भवति वा तत्र? तदपि वासना एव, संस्कारः एव। संस्कारः एव तदा। यतः अहम् अमुकः, अहम् अमुकः इति यः संस्कारः आसीत्, तस्य उपरि अहं ब्रह्म इति संस्कारः। उदाहरणं यथा चिन्तयतु, कश्चन बालः, टिपिकल् उदाहरणमस्ति, कश्चन बालः जन्मसमये बालः आसीत्, समयान्तरं प्राप्य वर्षान्तरेण तस्य मनसि अहं बालः पुरुषः इति यः बोधः आसीत्, तस्य स्थाने इदानीम् अहं स्त्री इति बोधः उपजायते, केस् भवति। अनन्तरम् अहं पुरुषः इति संस्कारः यः आसीत्, तस्य संस्कारस्य उपरि इदानीं कः संस्कारः अभवत्? अहं स्त्री इति संस्कारः अभवत्। अतः एका वासना आसीत्, तस्य उपरि द्वितीया वासना। अतः अहं ब्रह्म अस्मि इति निरन्तरं संस्कारः आवश्यकः अस्ति। अनन्तरं संस्कारः अपि लयं प्राप्नोति, क्षयं प्राप्नोति। तदा पुनः अहं ब्रह्म अस्मि इति स्मरणस्य आवश्यकता न भवति। किं कथमस्ति? यथा अहं पुरुषः इति कीदृशः संस्कारः अस्ति? निद्रायामपि अस्ति। न केवलं निद्रायां, स्वप्ने अपि अस्ति। अस्माकं सर्वेषाम् अनुभवः स्यात्। स्वप्ने कदापि काचित् बालिका, महिला स्वप्ने अहं पुरुषः इति स्वात्मानं पश्यति, अथवा पुरुषः स्वप्ने अहं महिला इति पश्यति। कदाचित्
एकं रोल् कर्तुं शक्नोति। नाटकमासीत्, तस्मिन् नाटके महिलायाः पात्रम् आवश्यकम् आसीत्, सर्वे पुरुषाः एव आसन्, अतः अहं महिलायाः पात्रं कृतवान्, परन्तु पात्रकरणसमये अपि अहं पुरुषः इति बोधः तस्य स्वप्ने अपि अस्ति। एषः बहु दृढः संस्कारः अस्ति। एतस्य संस्कारस्य उपरि अहं ब्रह्म इति संस्कारः एव आवश्यकः अस्ति। संस्कारस्य यथा विष अपहरणाय विषम्, तथैव दोष अपहरणाय दोषः। संस्कारः दोषः एव अस्ति, परन्तु दोषः यः आसीत् तस्य उपरि ब्रह्मरूपदोषः, ब्रह्मरूपसंस्कारः तत्र आरोपणीयः। एवं किमस्ति, सः संस्कारः क्षीणः भवति, अन्ततो गत्वा तस्य संस्कारस्य प्रभावः गच्छति। इदानीं केवलम् एकः एव संस्कारः तिष्ठति, ब्रह्मरूपसंस्कारः। अनन्तरं पुनः तस्य उपरि अन्यस्य संस्कारस्य अपेक्षा नास्ति, अथवा अन्यः संस्कारः भवितुमपि नार्हति। नित्यनिरन्तरं यथा पुरुषरूपेण स्मृतिः आसीत्, तदिदानीं नित्यनिरन्तरं स्मृतिः किमस्ति? अहं चैतन्यम् आत्मा इति, सर्वव्यापकः इति स्मृतिः अस्ति। यदा अहं चैतन्यम् आत्मा इति स्मृतिः भवति, तदा पुनः अहं ब्रह्म, अहं चैतन्यम् इति स्मरणस्य आवश्यकता न भवति, स्मरणं कर्तुम् आवश्यकता न भवति। अतः सः संस्कारः एकं कार्यं कृत्वा समाप्तिं गच्छति, तस्य कार्यं समाप्तं। ब्रह्माकार वृत्तिः संस्कारस्य कार्यं करोति। ब्रह्माकार वृत्तिः संस्कारस्य कार्यं करोति। अन्ततो गत्वा ब्रह्माकार वृत्तिः अपि किं करोति? ब्रह्मात्मनि स्वरूपं प्रति आनीय स्वयमपि विलुप्ता भवति। यथा वयं रात्रौ स्ट्रीट् लैट् कुर्मः, चिन्तयतु, एकस्मिन् दिने निर्वापणं विस्मृतं, सूर्योदयः अभवत्। सूर्योदयस्य अनन्तरं स्ट्रीट् लैट् यद्यपि प्रज्वलति, परन्तु तत् लैट्, तस्य योगदानं किमपि अस्ति? किमपि योगदानं नास्ति। यद्यपि ज्वलति, परन्तु तस्य प्रकाशः तस्मिन् महाप्रकाशे लयं प्राप्नोति। इत्युक्ते लैट् फ्यूज न भवति, लयं प्राप्नोति। एवं ब्रह्माकार वृत्तिः ब्रह्म पर्यन्तम् आनीय स्थापयति, अनन्तरं स्वयमपि लयं प्राप्नोति। यतः वृत्तिः अपि अविद्या एव अस्ति, अविद्या क्षेत्रे एव अस्ति, अनात्म क्षेत्रे एव अस्ति। वृत्तिः या कापि वृत्तिः भवतु, तथैव तस्य आशयः। तदेव यदा वयं ध्याने अपि यदा अहं निर्गुणोऽस्मि यदा चिन्तयामः, तदपि वासना एव। किमर्थं चेत् लयं न प्राप्तवन्तः इति कारणेन तदा अस्माकं चिन्तनमपि तदा तस्मिन् समये तु वासना एव भवति इति। अवगच्छामि, धन्यवादः। अस्तु, मिलामः तर्हि। एकं वक्तव्यमासीत्, पूर्वं न उक्तं। नीलभगिनी भवती सूचनामपि स्थापयतु। आगामिनी कक्षाद्वयं शुक्र सोम रविवासरयोः अहं यात्रायां भविष्यामि, यथा सर्वथा कथमपि शक्यं न भविष्यति। अतः कक्षाद्वयमपि नास्ति आगामिनि पर्याये। तदनन्तरं प्रायः अत्र समयपरिवर्तनं पुनः जायते। तर्हि तत्सर्वमपि सूचयतु। शिवरात्रि अपि अस्ति। धन्यवादः। शुभदिनं। शुभदिनं। शुभदिनम्। त्रिभवतां कृते।
धन्यवादः स्वामीजी। नारायण।